नमस्कार। अहं कोशात्की अधुना बालकाः खादेयुः परं तेभ्यः विदेशीभोजनं हि रोचते। धन्यवादः। अहम् अलाभु अस्ति। आं भगिनी त्वं सत्यं वदसि। फलशाकेषु एवं विटामिन् तत्त्वानि भवन्ति। विद्यालये अध्यापिका बालकान् इदम् अवश्यमेव पठेयुः। अहं बालकी अस्मि। बालकाः एतद् अवगच्छेयुः यत् हरितशाकानि शरीराय कैल्शियं तत्त्वं, लोहतत्त्वं, खनिजपदार्थानि, विटामिन् तत्त्वानि च यच्छन्ति। एतानि अस्माकं शरीराय विकासं कुर्वन्ति। अहं बालकः अस्मि। यूयं बालकान् न निन्देतु। अहं तुम सर्वेषां बालकानां प्रियः अस्मि। मम सर्वाणि व्यञ्जनानि तेभ्यः रोचन्ते। अहं व्यञ्जनम् अस्मि। अहं सर्वेभ्यः प्रियं बालकजनाः च मां खादितुम् आपत्तिं न कुर्वन्ति। तेभ्यः मम लप्सिका अतीव रोचते। अहं पलाव। बालकाः माम् अपि सलाड् माध्यमेन अति स्वदं खादन्ति। भो बालकाः, यूयं बर्गर् पिज़्ज़ा